अधिकारपरिग्रहपद्धतिः षष्ठी अधीष्टे पादुका सा मे यस्याः सा केतवासिभिः अन्वयव्यतिरेकाभ्याम् अन्वमीयत वैभवम् अधीष्टे पादुका सा मे यस्याः सा केतवासिभिः अन्वयव्यतिरेकाभ्याम् अन्वमीयत वैभवम् मोचितस्थिरचरानयत्नतः कोसलाञ्जनपदानुपास्महे येषु कांश्चन बभूव वत्सरान् दैवतं तनुजवैरिपादुका साम्राज्यसम्पदिवदासजनोचिता त्वं रामेण सत्यवचसा भरताय दत्ता सत्वां निवेश्य चरणावनिभद्रपीठे पृथ्वीं बुभोज बुभुजे च यशो विभूतिम् भोगाननन्यमनसां मणिपादुके त्वं पुष्णासि हन्त भजतामनुषङ्गसिद्धान् तेनैव नूनमभवद्भरतस्य साधोः अप्रार्थितं तदिह राज्यमवर्जनीयम् रामप्रयाणजनितं व्यपनीय शोकं रत्नासने स्थितवती मणिपादरक्षे पृथ्वीं निजेन यशसा विहितोत्तरीया एकातपत्रतिलकां भवती वितेने रामाज्ञया परवती परिगृह्य राज्यं रत्नासनं रघुकुलोचितमाश्रयन्ती शुद्धां पदावनि पुनर्भवती वितेने स्वातन्त्र्यलेशकलुषां भरतस्य कीर्तिं पौलस्त्यवीर वदनस्तबकावसानात् पुष्पाणि दण्डकवनेष्वपचेतुमिच्छोः रक्षाधुरं धृतवती मणिपादुके त्वं रामस्य मैथिलसुता सहिते प्रचारे पादावनिप्रचलचामरबृन्दमध्ये भद्रासनास्तरगता भवती विरेजे आकीर्णदिव्यसलिले कटके सुमेरोः अम्भोजिनीव कलहायितहंसयूथा मान्ये रघुद्वहपदे मणिपादुके त्वां विन्यस्य विग्रहवतीमिव राज्यलक्ष्मी आलोलमक्षवलयी भरतो जटावान् आलम्ब्य चामरमनन्यमनास्सि सेवे प्राप्ते दिवं दशरथे भरते विलक्षे पर्याकुलेषु भृशमुत्तरकोसलेषु त्वं चेदुपेक्षितवती कैवा भविष्यत् गोपायितुं गुहसखस्य विभोः पदं तत् भ्रातुर्यदम्बविरहात् भरते विषण्णे दाक्षिण्यमाश्रितवती मणिपादुके त्वम् आसीदशेषजगतां श्रवणामृतं तत् वाचालकाहळसहं बिरुदं तदा ते राज्यं तदा दशरथादनुरामतः प्राक् बिभ्राणया चरणरक्षिणि वीतखेदं तुल्याधिकारभजनेन बभूव धन्यः वंशस्त्वयाम्बमनुवंशमहीपतीनां वर्षाणि तानि वृषलो न तपांसि तेपे बालो न कश्चिदपि मृत्युवशं जगाम राज्ये तवाम्ब रघुपुङ्गवपादरक्षे नैवापरं प्रतिविधेयमभूत् प्रसक्तम् विश्वं त्वदाश्रितपदाम्बुजसम्भवाया यस्यां प्रतिष्ठितमिदं मणिपादरक्षे आसीदनन्यशरणा समये यथावत् सापि त्वया वसुमती विहितप्रतिष्ठा प्रायेण रामविरहव्यथिता तदानीम् उत्सङ्गमाश्रितवती तव राज्यलक्ष्मीः तामेव देवी ननुजीवयितुं जलार्द्राम् अङ्गीचकार भवती भरतोपनीताम्
वीरव्रतप्रणयिनि प्रथमे रघूणां प्राप्ते चिराय भरते व्रतमासिधारम् त्यक्त्वा पदावनि तदा विविधान् विहारान् एकासिका व्रतमपूर्वमवर्तयस्त्वम् काकुत्स्थपादविरह प्रतिपन्नमौनाम् निष्पन्दतामुपगतां मणिपादरक्षे आश्वासयन्निव मुहुर्भरतस्तदानीं शीतैरवीजयत चामरमारुतैस्त्वा यत्र क्वचिद्विहरतोऽपि पदारविन्दं लक्ष्यं मया रघुपतेरिति भावयन्त्या निःशेषमेव सहसा मणिपादरक्षे निष्कण्टकं जगदिदं विदधे भवत्या रामं त्वया विरहितं भरतं च तेन त्रातुं पदावनि तदा यदभूत् प्रतीतम् रामानुजस्य तव चाम्ब जगत्समस्तं जागर्ति तेन खलु जागरणव्रतेन अन्तःपुरे परिजनैः समयोपयातैः अभ्यर्चिता भवसि या विनयोपपन्नैः सा कोसलेश्वरपदावनि भूपतीना सङ्घट्टनं मकुटपङ्क्तिभिरन्वभूस्त्वम् प्राप्याधिकारमुचितं भुवनस्य गुप्तैः भद्रासनं भरतवन्दितमाश्रयन्त्या मध्येऽवतीर्णमिव माधवपादरक्षे मातस्त्वयापि मनुवंशमहीपतीना राजासने रघुकुलोद्वहपादरक्षे नीराजनं समभवत् समयोचितं ते श्लाघावसेन बहुशः परिघूर्णिताभिः सामन्तमौलिमणिमङ्गलदीपिकाभिः पृथ्वीपतीनां युगपत्किरीटाः प्रत्यर्थिनां प्राणितुमर्थिनां च प्राप्तुस्तदा राघवपादरक्षे त्वदीयमास्तानिकपादपीठम् प्रणम्य रङ्गेश्वरपादरक्षे दुरोपनीतैरुपदाविशेषैः सभाजयन्ति स्म तदा सभायाम् उच्चैस्तरामुत्तरकोसलास्त्वाम् अपावृतद्वारयन्त्रिताश्वम् रङ्गेशपादावनि पूर्वमासीत् त्वया यदृच्छा सुखसुप्तपान्थं रामे वनस्तेऽपि पदं रघूणाम् अनन्यभक्तिर्मणिपादुके त्वाम् अभ्यर्चयन् दाशरथिर्द्वितीयः विकल्प्यमानः प्रथमेन कीर्त्या वन्द्यः स्वयं व्योमसदां बभूव अरण्ययोग्यं पदमस्पृशन्ती रामस्य राजार्हपदे निविष्टा आस्थाननित्यासिकया निरास्थः स्वर्गौकसां स्वैरगतेर्विघातम् राजासने चेद्भवती निषण्णा रङ्गेशपादावनि तन्न चित्रम् यत्राधिरूढाः क्रमशः पुरा त्वाम् उत्तंसयन्ते रघुसार्वभौमाः भद्रासनं चेत् परिवृत्तमासीत् देवीक्षणं दक्षिणतो मुखं ते कथं भवेत् काञ्चनपादरक्षे रामस्य रक्षो मृगया विहारः यावत् त्वया राघवपादरक्षे जिगीषिता राक्षसराजधानी मालेव तावल्लुलिता मदान्धैः उद्यानशाखा मृगयूथपैस्ते महीक्षितां राघवपादरक्षे भद्रासनस्थां भवतीं स्पृशन्तः पूर्वं तथा त्वे नियतेऽपि भूयः कल्याणतामानशिरे किरीटाः अनिच्छतः पाण्डरमातपत्रं पित्रा वितीर्णं मणिपादरक्षे आसीत् त्वदर्थं विधृतेन तेन छाया समग्रा भरतस्य मौळौ पादुके रघुपतौ यदृच्छया प्रस्थिते वनविहारकौतुकात् आधिराज्यमधिगम्यते युवा अक्षतं वसुमतीमरक्षतम्
रघुवीरपदानुषङ्गमात्रात् परिबर्हेषु निवेशिता यदि त्वम् अधिकारदिने कथं पुनस्ते परिवारास्तव पादुके बभूवुः पुरुषार्थचतुष्टयार्थिनीनां परिषत्ते महितावसिष्ठमुख्यैः क्रयविक्रयपट्टणं प्रजानाम् अभवत् काञ्चन पादुके तदानीम् मनुजत्वतिरोहितेन शक्ये वपुषैकेन विरोधिनां निरासे अभजद्भरतादिभेदमीशः स्वयमाराधयितुं पदावनि त्वाम् मगधाङ्गकलिङ्गवङ्गमुख्यान् विमतान् रन्ध्रगवेषिणः ससैन्यान् रघुपुङ्गवपादुके विजिज्ञे भरतः शासनमुद्वहन् भवत्याः अनितरवहनीयं मन्त्रिमुख्यैर्यदा तत् त्वयि विनिहितमासीत् सूर्यवंशाधिराज्यम् रघुपतिपदरक्षे रत्नपीठे तदानीं श्रियमिव ददृशुस्त्वां सादरं लोकपालाः परिहृतदण्डकाद्वगमनं पदरक्षिणि तत् परिणतविश्वसम्पदुदयं युवयोर्द्वितयं रघुपतिरत्नपीठमधिरुह्य तदा विदधे व्यपगतवैरिभूपनिलयं वसुधावलयम् प्राप्तोदया तदानीं किमपि तमस्तन्निराकरोद्भवति तनुरिव मनुकुलजनुषां प्रसवित्री रत्नपादुके सवितुः प्राप्तोदया तदानीं किमपि तमस्तन्निराकरोद्भवति तनुरिव मनुकुलजनुषां प्रसवित्री रत्नपादुके सवितुः इति श्रीकवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे अधिकारपरिग्रहपद्धतिः षष्ठी।